नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 14-15 श्लोकौ अहमत्र पठामि। अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यः यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। अतः श्लोकस्य पदच्छेदः अन्नात् भवन्ति भूतानि पर्जन्यात् अन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्म अक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। अथ अस्य अन्वयः अन्नाद् भूतानि भवन्ति पर्जन्याद् अन्नसम्भवः यज्ञाद् पर्जन्यः भवति यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं ब्रह्म अक्षरसमुद्भवम् इति विद्धि तस्माद् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। अनन्तरं श्लोकस्य सारांशश्च अन्नाद् जन्तवः वर्षाद् अन्नानि यज्ञाद् वर्षः कर्मणः यज्ञश्च सम्भवति कर्मागमः वेदाद् एव परब्रह्माद् ब्रह्मोत्पत्तिश्च अतः सर्वत्र व्यापितः परब्रह्म सदा यज्ञे प्रतिष्ठितः इति उच्यते। धन्यवादः।